सर्वकल्याणधातरं सर्वापत्निवारकम् अपारकरुणामूर्तिम् आञ्जनेयं नमाम्यहम्। सर्वकल्याणधातरं सर्वापत्तिनिवारकम् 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 अपारकरुणामूर्तिम् आञ्जनेयं नमाम्यहम्। सर्वकल्याणधातरं सर्वापत्निवारकम् अपारकरुणामूर्तिम् आञ्जनेयं नमाम्यहम्। सर्वकल्याणधातरं सर्वापत्तिनिवारकम् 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 अपारकरुणामूर्तिम् आञ्जनेयं नमाम्यहम्। सर्वकल्याणधातरं सर्वापत्निवारकम् अपारकरुणामूर्तिम् आञ्जनेयं नमाम्यहम्। सर्वकल्याणधातरं सर्वापत्तिनिवारकम् अपारकरुणामूर्तिम् आञ्जनेयं नमाम्यहम्। सर्वकल्याणधातरं सर्वापत्तिनिवारकम्
सर्वकल्याणधातरम् सर्वापत्निवारकम् अपारकरुणामूर्तिम् आञ्जनेयं नमाम्यहम्। सर्वकल्याणधातरम् सर्वापत्तिनिवारकम् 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 अपारकरुणामूर्तिम् आञ्जनेयं नमाम्यहम्। सर्वकल्याणधातरम् सर्वापत्निवारकम् अपारकरुणामूर्तिम् आञ्जनेयं नमाम्यहम्। सर्वकल्याणधातरम् सर्वापत्तिनिवारकम् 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 अपारकरुणामूर्तिम् आञ्जनेयं नमाम्यहम्। सर्वकल्याणधातरम् सर्वापत्निवारकम् अपारकरुणामूर्तिम् आञ्जनेयं नमाम्यहम्। सर्वकल्याणधातरम् सर्वापत्तिनिवारकम् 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 अपारकरुणामूर्तिम् आञ्जनेयं नमाम्यहम्। सर्वकल्याणधातरम् सर्वापत्निवारकम् अपारकरुणामूर्तिम् आञ्जनेयं
नमाम्यहम् सर्वकल्याणकातरं सर्वापत्तिनिवारकम् अपार करुणामूर्तिम् आञ्जनेयं नमाम्यहम् सर्वकल्याणकातरं सर्वापत्तिनिवारकम् अपार करुणामूर्तिम् आञ्जनेयं नमाम्यहम् सर्वकल्याणकातरं सर्वापत्तिनिवारकम् अपार करुणामूर्तिम् आञ्जनेयं नमाम्यहम् सर्वकल्याणकातरं सर्वापत्तिनिवारकम् अपार करुणामूर्तिम् आञ्जनेयं नमाम्यहम् सर्वकल्याणकातरं सर्वापत्तिनिवारकम् अपार करुणामूर्तिम् आञ्जनेयं नमाम्यहम् सर्वकल्याणधातरं सर्वापत्निवारकम् अपारकरुणामूर्तिम् आञ्जनेयं नमाम्यहम् सर्वकल्याणकातरं सर्वापत्तिनिवारकम् अपार करुणामूर्तिम् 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 आञ्जनेयं नमाम्यहम् सर्वकल्याणधातरं सर्वापत्निवारकम् अपारकरुणामूर्तिम् आञ्जनेयं नमाम्यहम् सर्वकल्याणकातरं सर्वापत्तिनिवारकम् अपार करुणामूर्तिम् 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 आञ्जनेयं नमाम्यहम् सर्वकल्याणधातरं सर्वापत्निवारकम् अपारकरुणामूर्तिम् आञ्जनेयं नमाम्यहम् सर्वकल्याणकातरं सर्वापत्तिनिवारकम् अपार करुणामूर्तिम् आञ्जनेयं
सर्वकल्याणधातरम् सर्वापत्निवारकम् अपारकरुणामूर्तिम् आञ्जनेयं नमाम्यहम्। सर्वकल्याणधातरम् सर्वापत्तिनिवारकम् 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 अपारकरुणामूर्तिम् आञ्जनेयं नमाम्यहम्। सर्वकल्याणधातरम् सर्वापत्निवारकम् अपारकरुणामूर्तिम् आञ्जनेयं नमाम्यहम्। सर्वकल्याणधातरम् सर्वापत्तिनिवारकम् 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 अपारकरुणामूर्तिम् आञ्जनेयं नमाम्यहम्। सर्वकल्याणधातरम् सर्वापत्निवारकम् अपारकरुणामूर्तिम् आञ्जनेयं नमाम्यहम्। सर्वकल्याणधातरम् सर्वापत्तिनिवारकम् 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 अपारकरुणामूर्तिम् आञ्जनेयं नमाम्यहम्। सर्वकल्याणधातरम् सर्वापत्निवारकम् अपारकरुणामूर्तिम् आञ्जनेयं
नमाम्यहम् सर्वकल्याणकातरं सर्वापत्तिनिवारकम् अपार करुणामूर्तिम् आञ्जनेयं नमाम्यहम् सर्वकल्याणकातरं सर्वापत्तिनिवारकम् अपार करुणामूर्तिम् आञ्जनेयं नमाम्यहम् सर्वकल्याणकातरं सर्वापत्तिनिवारकम् अपार करुणामूर्तिम् आञ्जनेयं नमाम्यहम् सर्वकल्याणकातरं सर्वापत्तिनिवारकम् अपार करुणामूर्तिम् आञ्जनेयं नमाम्यहम् सर्वकल्याणकातरं सर्वापत्तिनिवारकम् अपार करुणामूर्तिम् आञ्जनेयं नमाम्यहम् सर्वकल्याणधातरं सर्वापत्निवारकम् अपार करुणामूर्तिम् आञ्जनेयं नमाम्यहम् सर्वकल्याणकातरं सर्वापत्तिनिवारकम् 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 अपार करुणामूर्तिम् आञ्जनेयं नमाम्यहम् सर्वकल्याणधातरं सर्वापत्निवारकम् अपार करुणामूर्तिम् आञ्जनेयं नमाम्यहम् सर्वकल्याणकातरं सर्वापत्तिनिवारकम् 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 अपार करुणामूर्तिम् आञ्जनेयं नमाम्यहम् सर्वकल्याणधातरं सर्वापत्निवारकम् अपार करुणामूर्तिम् आञ्जनेयं नमाम्यहम् सर्वकल्याणकातरं सर्वापत्तिनिवारकम् अपार करुणामूर्तिम् आञ्जनेयं
सर्वकल्याणधातरम् सर्वापत्निवारकम् अपारकरुणामूर्तिम् आञ्जनेयं नमाम्यहम्। सर्वकल्याणधातरम् सर्वापत्तिनिवारकम् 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 अपारकरुणामूर्तिम् आञ्जनेयं नमाम्यहम्। सर्वकल्याणधातरम् सर्वापत्निवारकम् अपारकरुणामूर्तिम् आञ्जनेयं नमाम्यहम्। सर्वकल्याणधातरम् सर्वापत्तिनिवारकम् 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 अपारकरुणामूर्तिम् आञ्जनेयं नमाम्यहम्। सर्वकल्याणधातरम् सर्वापत्निवारकम् अपारकरुणामूर्तिम् आञ्जनेयं नमाम्यहम्।